ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಚೈತ್ರ ಹುಣ್ಣಿಮೆ. ಈ ಹುಣ್ಣಿಮೆಯ ದಿನ ಹರ್ಷಣ ಯೋಗವೂ ಬಂದಿದೆ. ಹರ್ಷಣ ಯೋಗದ ಚೈತ್ರ ಹುಣ್ಣಿಮೆಯ ಈ ದಿನ ನಾನು ಶ್ರೀ ಶನಿ ಅಷ್ಟೋತ್ತರ ಶತನಾಮ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಪೂರ್ತಿ 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಹರ್ಷ ಅಂದರೆ ಸಂತೋಷ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಪಿತೃದೋಷ ಪರಿಹಾರವಾಗ್ತದೆ, ದೀರ್ಘಾಯುಷ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಆಪತ್ತಿನ ಪರಿಸ್ಥಿತಿಯಿಂದ ಈ ಮಂತ್ರ ಹೊರಗೆ ತೆಗೆಯುತ್ತದೆ. ವಿಶೇಷ ಫಲವು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ಸರ್ವಾಭೀಷ್ಟ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಇವತ್ತು ಶನಿದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ಕಪ್ಪು ಎಳ್ಳನ್ನು ಶನಿದೇವರಿಗೆ ಅರ್ಪಿಸಿ ಮತ್ತು ಶನಿದೇವರಿಗೆ ಏಳು ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿ ಬನ್ನಿ. ನಿನ್ನೆಯ ಪ್ರಶ್ನೆಗೆ ಉತ್ತರ ಹಾಗೂ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ಹನುಮ ಜಯಂತಿಯ ವಿಡಿಯೋದಲ್ಲಿ ಹಾಕಿದ್ದೇನೆ. ಆ ವಿಡಿಯೋವನ್ನು ಕೂಡ ನೋಡಿ ಬನ್ನಿ. ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಚೈತ್ರ ಅಮಾವಾಸ್ಯೆ ವಿಶೇಷ ಶನಿ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ನಮೋ ಶನಿದೇವ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ ಆಯುಷ್ಯಕಾರಣಾಯ ಆಪದುದ್ಧರ್ತ್ರೇ ಚ ನಮೋ ನಮಃ. ಅಶೇಷಜನವಂದ್ಯಾಯ ವಿಶೇಷಫಲದಾಯಿನೇ. ಸ್ತುತ್ಯಾಯ ಸ್ತೋತ್ರಗಮ್ಯಾಯ ಭಕ್ತಿವಶ್ಯಾಯ ಭಾನವೇ. आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे आयुष्यकारणाय आपदुद्धर्त्रे च नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने।